कवीनां चेतोवत् नखररुचिसम्पर्कि विबुधस्रवन्ती स्रोतोवत् पटुमुखरितं हंसकरवैः दिनारम्भश्रीवत् नियतम् अरुणच्छायसुभगं मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगम्। सदा किं सम्पर्कात् प्रकृतिकठिनैः नाकिमुकुटैः तटैर्नीहाराद्रेः अधिकमणुना योगिमनसा विभिन्ते सम्मोहं शिशिरयति भक्तान् अपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगळम्। पवित्राभ्याम् अम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभम् अभिभूतैः सचकितैः प्रवाळैः अम्भोजैरपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः। चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमध्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगळी। सुराणाम् आनन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिः विसृमरतमःखण्डनतया पयोजश्रीद्वेषव्रतरततया त्वच्छरणयोः विलासः कामाक्षि प्रकटयति नैशाकरदशाम्। सितिम्ना कान्तीनां नखरजनुषां पादनളിनच्छवीनां शोणिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दारग्रथितनवबन्धूककुसुमस्रजां सामीचीन्यं सुरपुरपुरन्ध्रीकचभराः। स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रं दरमपि च लेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनളിननामा विजयते। नखश्रीसन्नद्धस्तबकनिचितः स्वैश्च किरणैः पिशङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः सतां गम्यः शङ्के सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये। वषट्कुर्वन् माञ्जीरजकलकलैः कर्मलहरी हविंषि प्रोद्दण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातः तव चरणयज्वा गिरिसुते। महामन्त्रं किञ्चित् मणिकटकनादैः मृदुजपन् क्षिपन्दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममतापिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम्। उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षि प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं नखरुचिपटेन अङ्घ्रियुगळी पुरन्ध्री ते मातः स्वयमभिसरत्येव हृदयम्। दिनारम्भः सम्पन्नलिनविपिनानाम् अभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पादस्मरणमहिमा शैलतनये। धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रथनपटुकामाक्षि पदवीं पदन्ते पातङ्गीं परिकलयते पर्वतसुते। शनैस्तीर्त्वा मोहाम्बुधिम् अथ समारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवल्लभीं लभन्ते निःश्रेणीमिव झटिति कामाक्षि चरणं पुरश्चर्याभिस्ते पुरमथनसीमन्तिनि जनाः। प्रचण्डात्तिक्षोभ प्रमथनकृते प्रातिभ सरित्प्रवाहप्रोद्दण्डीकरणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणप्रसादौन्मुख्याय स्पृहयति जनोऽयं जननि ते। मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणति दरिद्राणसुषमा गुणोत्कर्षान् माञ्जीरजकलकलैः तर्जनपटुः प्रवाळं कामाक्ष्याः परिहसति पादाब्जयुगळी। जगद्रक्षा दक्षा जलजरुचि शिक्षापटुतरा समैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वैः लीला लोला श्रुतिषु सुरपालादि मुकुटी तटीसीमा धाम तव जननि कामाक्षि पदयोः। गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत्परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये। अविश्रान्तं पङ्कं यदपि कलयन् यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दधदपि च गच्छन् अतुलतां गिरां मार्गं पादः गिरिवरसुते लङ्घयति ते। प्रवाळं सव्रीळं विपिनविवरे वेपयति या स्फुरल्लीलं बालातपम् अधिकबालं वदति या रुचिं सान्ध्यां वन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनளிनपाटल्यलहरी। किरञ्जोत्स्नारीतिं नखमुखरुचाहंसमनसां वितन्वानः प्रीतिं विकचतरुणाम्भोरुहरुचिः प्रकाशः श्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूडप्रियतमे। नखाङ्कुरस्मेरद्युतिविमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतम् अमलमास्वाद्य नियतम् उदञ्चन्मञ्जीरस्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरताम्। भवाम्भोधौ नौकां जडिमविपिने पावकशिखाम् अमर्त्येन्द्रादीनाम् अधिमुकुटमुत्तंसकलिकां जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्याः मनसि कलये पादयुगळीम्। परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमतां मनोज्ञस्त्वत्पादः मणिमुकुरमुद्रां कलयते यदीयां कामाक्षि प्रकृतिमसृणाः शोधकदशां विधातुं चेष्टन्ते बलरिपुवधूटीकचभराः। अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तः प्रौढं नखरुचिसटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमोवेतण्डेन्द्रं तव चरणकण्ठीरवपतिः। पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्य शनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैः चमत्कृत्या शङ्के चरणयुगळी चाटुरचनाः।